अथ श्री विष्णुविजयस्तोत्रम्। देवा ऊचुः नतास्म विष्णु जगदादिभूतं सुरासुरेन्द्रं जगता प्रपालकं यन्नाभिपद्मा किल पद्मयोनिर्बभूव तं वै शरणं गतः स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रिविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे शितिवाससे नमो। नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनात्रे नामः पुनः क्रोडवपुर्धराय जगद्धितार्थ च युगे युगे भवान् बिभर्ति रूपं त्वसुराभवाय निषीदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः। यक्षेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देहहितार्थमेव निपातितो देवधर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि। त्वमेव कालान् गृहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारणं न ते परं जीवमजीवमीश। यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वरिते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कतमोऽपि देव ज्ञातुर्महर्त्य विपकञ्च बुद्धिः। ऋते भवत्पादपरायणं जनं तेनागतः स्मः शरणं शरण्यं। व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं वो युष्मस्तोत्रेण साम्प्रतं य इदं प्रपठेद्भक्त्या विजयस्तोत्रं मादरात् न तस्य दुर्लभं देवा त्रिषु लोकेषु किञ्चन। गवां शतसहस्रस्य सम्यग्दस्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाश्रवणान्नरः। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। अथ श्री विष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात्। पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु। चक्रे जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः। ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलधृग्विष्णुः पद्मकिञ्जल्कल्मसन्निभः। आग्नेयामरविन्दाक्षो मुसले मधुसूदनः। त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः। वायव्यां माधवो वज्रे तरुणादित्यसन्निभः। ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः। विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः। अधश्च पद्मनाभो मे सहस्रांशु समप्रभः। सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः। इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः। स बाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः। एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः। एवं रक्षाविधायाथ दुर्धर्षो जायते नरः। सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। अथ श्री अष्टलक्ष्मीस्तोत्रम्। सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममये। मुनिगणवन्दितमोक्षप्रदायिनि मञ्जुले भाषिणि वेदनुते। पङ्कजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुते। जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम्। ऐकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये। क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते। मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते। जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये। सुरगणपूजितशीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते। भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते। जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये। रथगजतुर्गपदादिसमावृत्तिपरिजनमण्डितलोकनुते। हरिहर ब्रह्मसुपूजितसेविततापनिवारणपादयुते। जय जय हे मधुसूदन कामिनि गजलक्ष्मी परिपालय माम्। ऐ खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये। गुणगणवारिधिलोकहितैषिणि स्वरसप्तभूषितगाननुते। सकलसुरासुरदेवमुनीश्वरमानववन्दितपादयुते। जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि सदा पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये। अनुदिनमर्चितकुङ्कुमधूसरभूषितवासितवाद्यनुते। कनकधरास्तुतिवैभववन्दितशङ्करदेशिकमान्यपदे। जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम्। प्रणतसुरेश्वरि भारति भार्गवि लोकविनाशिनि रत्नमये मणिमयभूषित कर्णविभूषण शान्ति समावृत हास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मि सदा पालय माम्। धिमि धिमि धिं धिमि धिं धिमि धिं धिमि दुन्दुभिनादसुपूर्णमये घुम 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 शङ्खनिनादसुवाद्यनुते वेदपुराणेतिहाससुपूजितवैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मी परिपालय मां, धनलक्ष्मी परिपालय मां। अथ श्री सर्वमङ्गलास्तोत्रम्। ब्रह्मोवाच। दुर्गे शिवे भये माये नारायणि सनातनी जये मे मङ्गलं देहि नमस्ते सर्वमङ्गले। दैत्यनाशार्थवचनो दकारः परिकीर्तितः उकारो विघ्ननाशार्थ वाचको वेदसम्मतः रेफो रोगघ्नवचनो गश्च पापघ्नवाचकः भयशत्रुघ्नवचनाश्च आकारः परिकीर्तितः। स्मृत्युक्तिस्मरणाद्यस्या एते नश्यन्ति निश्चितम् अतो दुर्गा हरेः शक्तिर्हरिणा परिकीर्तिता। विपत्तिवाचको दुर्गा आकारो नाशवाचकः दुर्गं नश्यति या नित्यं सा च दुर्गा प्रकीर्तिता। दुर्गे दैत्येन्द्रवचनो वाकारो नाशवाचकः तं ननाश पुरा तेन बुधै दुर्गाः प्रकीर्तिता। सश्च कल्याणवचन इकारोत्कृष्टवाचकः समूहवाचकश्चैव वाकारो दातृवाचकः। श्रेयः सङ्घोत्कृष्टदात्री शिवा तेन प्रकीर्तिता। शिवराशिर्मूर्तिमते शिवा तेन प्रकीर्तिता। शिवो हि मोक्षवचना साकारो दातृवाचकः स्वयं निर्वाणदात्रीया सा शिवा परिकीर्तिता। अभयो भयनाशोक्तस् आकारो दातृवाचकः प्रददात्यभयं सद्यः सा भया परिकीर्तिता। राजश्रीवचनो माश्च याश्च प्रापणवाचकः तां प्रापयति या नित्यं सा माया परिकीर्तिता। माश्च मोक्षार्थवचनो याश्च प्रापणवाचकः तं प्रापयति या सद्यः सा माया परिकीर्तिता। नारायणार्धाङ्गभूता तेन तुल्या च तेजसा सदा तस्य शरीरस्था तेन नारायणी स्मृता। निर्गुणस्य च नित्यस्य वाचकश्च सनातनः सदा नित्या निर्गुणाया कीर्तिता सा सनातनी। जयः कल्याणवचनो ह्याकारो दातृवाचकः जयं ददाति या नित्यं सा जया परिकीर्तिता। सर्वमङ्गलशब्दश्च सम्पूर्णैश्वर्यवाचकः। आकारो दातृवचनस्तदात्री सर्वमङ्गला। नामाष्टकमिदं सारं नामार्थः सह संयुतं। नारायणेन यद्रक्तं ब्रह्मणे नाभिपङ्कजे। तस्मै दत्त्वा निद्रितश्च बभूव जगतां पतिः। मधुकैटभो दुर्दान्तौ ब्रह्माणां हस्तुमुद्यतौ। स्तोत्रेणानेन स ब्रह्मा स्तुतिं नत्वा चकारः। साक्षात्स्तुता तदा दुर्गा ब्रह्मणे कवचं ददौ। इति श्री ब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे ब्रह्मकृत सर्वमङ्गलास्तोत्रम्। अथ श्री कामाख्यास्तोत्रम्। अथ श्री विष्णुविजयस्तोत्रम्। देवा ऊचुः नतास्म विष्णु जगदादिभूतं सुरासुरेन्द्रं जगता प्रपालकं। यन्नाभिपद्मा किल पद्मयोनिर्बभूव तं वै शरणं गताः स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे। नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते क्षत्रिविनाशनाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। म्लेच्छान्तकायापि च कल्किनात्रे नामः पुनः क्रोडवपुर्धराय। जगद्धितार्थ च युगे युगे भवान् बिभर्ति रूपं त्वसुराभवाय। निषीदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः। यक्षेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार। स वै त्वया देहहितार्थमेव निपातितो देवधर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव। पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि। त्वमेव कालान् गृहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले। अतो भवानेव च विश्वकारणं न ते परं जीवमजीवमीश। यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं। सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वरिते च किञ्चित्। अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं। ततो भवन्तं कतमोऽपि देव ज्ञातुर्महर्त्य विपकञ्च बुद्धिः। ऋते भवत्पादपरायणं जनं तेनागतः स्मः शरणं शरण्यं। व्यास उवाच। ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः। तुष्टोऽस्मि देवा भद्रं वो युष्मस्तोत्रेण साम्प्रतं। य इदं प्रपठेद्भक्त्या विजयस्तोत्रं मादरात्। न तस्य दुर्लभं देवा त्रिषु लोकेषु किञ्चन। गवां शतसहस्रस्य सम्यग्दस्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाश्रवणान्नरः। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महाज्ञानं न भूतं न भविष्यति। अथ श्री विष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः। केशवः पातु पादौ मे जङ्घे नारायणोऽवतु। माधवो मे कटिं पातु गोविन्दो गुह्यमेव च। नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः। उरु त्रिविक्रमः पातु हृदयं पातु मे नरः। श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम। पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः। निर्भयो जायते भूत वेतालग्रहराक्षसात्। पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः। ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलधृग्विष्णुः पद्मकिञ्जल्कल्मसन्निभः। आग्नेयामरविन्दाक्षो मुसली मधुसूदनः। त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः। वायव्यां माधवो वज्रे तरुणादित्यसन्निभः। ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः। विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः। अधश्च पद्मनाभो मे सहस्रांशु समप्रभः। सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः। इन्द्रगोपप्रभः पायात् पाशहस्तो पराजितः। स बाह्याभ्यन्तरे देहमव्याद्यामोदरो हरिः। एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः। एवं रक्षाविधायाथ दुर्धर्षो जायते नरः। सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। अथ श्री अष्टलक्ष्मीस्तोत्रम्। सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममये। मुनिगणवन्दितमोक्षप्रदायिनि मञ्जुले भाषिणि वेदनुते। पङ्कजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुते। जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम्। ऐकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये। क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते। मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते। जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये। सुरगणपूजितशीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते। भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते। जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये। रथ गज तुरग पदादि समावृत्ति परिजन मंडित लोकनुते। हरिहर ब्रह्म सुपूजित सेवित ताप निवारण पादयुते। जय जय हे मधुसूदन कामिनी गजलक्ष्मी परिपालय माम्। ऐ खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये। गुणगणवारिधि लोकहितैषिणि स्वरसप्तभूषित गाननुते। सकलसुरासुरदेवमुनीश्वर मानववन्दित पादयुते। जय जय हे मधुसूदन कामिनी संतान लक्ष्मी सदा पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञान विकासिनि गानमये। अनुदिनमर्चित कुङ्कुमधूसर भूषित वासित वाद्यनुते। कनकधरास्तुति वैभव वन्दित शङ्कर देशिक मान्यपदे। जय जय हे मधुसूदन कामिनी विजयलक्ष्मी सदा पालय माम्। प्रणत सुरेश्वरि भारति भार्गवी लोकविनाशिनि रत्नमये। मणिमय भूषित कर्ण विभूषण शांति समावृत हास्य मुखे। नवनिधिदायिनि कलिमलहारिणि कामित फलप्रद हस्तयुते। जय जय हे मधुसूदन कामिनी विद्यालक्ष्मी सदा पालय माम्। धिमि धिमि धिं धिमि धिं धिमि धिं धिमि दुन्दुभिनाद सुपूर्णमये। घुम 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 शंख निनाद सुवाद्यनुते। वेद पुराणेतिहास सुपूजित वैदिक मार्ग प्रदर्शयुते। जय जय हे मधुसूदन कामिनी धनलक्ष्मी परिपालय मां। धनलक्ष्मी परिपालय मां। अथ श्री सर्वमंगलास्तोत्रम्। ब्रह्मोवाच। दुर्गे शिवे भये माये नारायणि सनातनी। जये मे मंगलं देहि नमस्ते सर्वमंगले। दैत्यनाशार्थवचनो दकारः परिकीर्तितः। उकारो विघ्ननाशार्थ वाचको वेदसम्मतः। रेफो रोगघ्नवचनो गश्च पापघ्नवाचकः। भयशत्रुघ्नवचनाश्च आकारः परिकीर्तितः। स्मृत्युक्तिस्मरणाद्यस्या एते नश्यन्ति निश्चितम्। अतो दुर्गा हरेः शक्तिर्हरिणा परिकीर्तिता। विपत्तिवाचको दुर्गा आकारो नाशवाचकः। दुर्गं नश्यति या नित्यं सा च दुर्गा प्रकीर्तिता। दुर्गे दैत्येन्द्रवचनो वाकारो नाशवाचकः। तं ननाश पुरा तेन बुधै दुर्गाः प्रकीर्तिता। सश्च कल्याणवचन इकारोत्कृष्टवाचकः। समूहवाचकश्चैव वाकारो दातृवाचकः। श्रेयः संघोत्कृष्टदात्री शिवा तेन प्रकीर्तिता। शिवराशिर्मूर्तिमते शिवा तेन प्रकीर्तिता। शिवो हि मोक्षवचना साकारो दातृवाचकः। स्वयं निर्वाणदात्री या सा शिवा परिकीर्तिता। अभयो भयनाशोक्तस् आकारो दातृवाचकः प्रददात्यभयं सद्यः सा भया परिकीर्तिता। राजश्रीवचनो माश्च याश्च प्रापणवाचकः तां प्रापयति या नित्यं सा माया परिकीर्तिता। माश्च मोक्षार्थवचनो याश्च प्रापणवाचकः तं प्रापयति या सद्यः सा माया परिकीर्तिता। नारायणार्धाङ्गभूता तेन तुल्या च तेजसा सदा तस्य शरीरस्था तेन नारायणी स्मृता। निर्गुणस्य च नित्यस्य वाचकश्च सनातनः सदा नित्या निर्गुणाया कीर्तिता सा सनातनी। जयः कल्याणवचनो ह्याकारो दातृवाचकः जयं ददाति या नित्यं सा जया परिकीर्तिता। सर्वमङ्गलशब्दश्च सम्पूर्णैश्वर्यवाचकः आकारो दातृवचनस्तदात्री सर्वमङ्गला। नामाष्टकमिदं सारं नामार्थः सह संयुतं नारायणेन यद्रक्तं ब्रह्मणेनाभिपङ्कजे तस्मै दत्त्वा निद्रितश्च बभूव जगतां पतिः। मधुकैटभो दुर्दान्तौ ब्रह्माणां हस्तुमुद्यतौ स्तोत्रेणानेन स ब्रह्मा स्तुतिं नत्वा चकारः साक्षात्स्तुता तदा दुर्गा ब्रह्मणे कवचं ददौ। इति श्री ब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे ब्रह्मकृत सर्वमङ्गलास्तोत्रम्। अथ श्री कामाख्यास्तोत्रम्। अथ श्री विष्णुविजयस्तोत्रम्। देवा ऊचुः नतास्म विष्णु जगदादिभूतं सुरासुरेन्द्रं जगता प्रपालकं यन्नाभिपद्मा किल पद्मयोनिर्बभूव तं वै शरणं गताः स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रिविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो। नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनात्रे नामः पुनः क्रोडवपुर्धराय जगद्धितार्थ च युगे युगे भवान् बिभर्ति रूपं त्वसुराभवाय निषीदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यक्षेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देहहितार्थमेव निपातितो देवधर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालान् गृहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारणं न ते परं जीवमजीवमीश। यत्किञ्च भूतं च भविष्वरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वरिते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कतमोऽपि देव ज्ञातुर्महर्त्यविपकञ्च बुद्धिः ऋते भवत्पादपरायणं जनं तेनागतः स्मः शरणं शरण्यं। व्यास उवाच। ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं वो युष्मस्तोत्रेण साम्प्रतं य इदं प्रपठेद्भक्त्या विजयस्तोत्रं मादरात् न तस्य दुर्लभं देवा त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यग्दस्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाचवणान्नरः। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। अथ श्री विष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जल्कल्मसन्निभः आग्नेयामरविन्दाक्षो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः स बाह्याभ्यन्तरे देहमव्याद्यामोदरो हरिः एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः। एवं रक्षाविधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। अथ श्री अष्टलक्ष्मीस्तोत्रम्। सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममये मुनिगणवन्दितमोक्षप्रदायिनि मञ्जुले भाषिणि वेदनुते पङ्कजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुते। जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम्। अयि कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजितशीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रथगजतुर्गपदादिसमावृत्तिपरिजनमण्डितलोकनुते हरिहर ब्रह्मसुपूजितसेविततापनिवारणपादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी परिपालय माम्। अयि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधिलोकहितैषिणि स्वरसप्तभूषितगाननुते सकलसुरासुरदेवमुनीश्वरमानववन्दितपादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि सदा पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चितकुङ्कुमधूसरभूषितवासितवाद्यनुते कनकधरास्तुतिवैभववन्दितशङ्करदेशिकमान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम्। प्रणतसुरेश्वरि भारति भार्गवि लोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषणशान्तिसमावृतहास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मि सदा पालय माम्। धिमि धिमि धिं धिमि धिं धिमि धिं धिमि दुन्दुभिनादसुपूर्णमये घुम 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 शङ्खनिनादसुवाद्यनुते वेदपुराणेतिहाससुपूजितवैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मी परिपालय माम्। धनलक्ष्मी परिपालय माम्। अथ श्री सर्वमङ्गलास्तोत्रम्। ब्रह्मोवाच। दुर्गे शिवे भये माये नारायणि सनातनी जये मे मङ्गलं देहि नमस्ते सर्वमङ्गले। दैत्यनाशार्थवचनो दकारः परिकीर्तितः उकारो विघ्ननाशार्थ वाचको वेदसम्मतः। रेफो रोगघ्नवचनो गश्च पापघ्नवाचकः भयशत्रुघ्नवचनाश्च आकारः परिकीर्तितः। स्मृत्युक्तिस्मरणाद्यस्या एते नश्यन्ति निश्चितम्। अतो दुर्गा हरेः शक्तिर्हरिणा परिकीर्तिता। विपत्तिवाचको दुर्गा आकारो नाशवाचकः। दुर्गं नश्यति या नित्यं सा च दुर्गा प्रकीर्तिता। दुर्गे दैत्येन्द्रवचनो वाकारो नाशवाचकः। तं ननाश पुरा तेन बुधै दुर्गाः प्रकीर्तिता। सश्च कल्याणवचन इकारोत्कृष्टवाचकः। समूहवाचकश्चैव वाकारो दातृवाचकः। श्रेयः सङ्घोत्कृष्टदात्री शिवा तेन प्रकीर्तिता। शिवराशिर्मूर्तिमते शिवा तेन प्रकीर्तिता। शिवो हि मोक्षवचना साकारो दातृवाचकः। स्वयं निर्वाणदात्रीया सा शिवा परिकीर्तिता। अभयो भयनाशोक्तस् आकारो दातृवाचकः। प्रददात्यभयं सद्यः सा भया परिकीर्तिता। राजश्रीवचनो माश्च याश्च प्रापणवाचकः। तां प्रापयति या नित्यं सा माया परिकीर्तिता। माश्च मोक्षार्थवचनो याश्च प्रापणवाचकः। तं प्रापयति या सद्यः सा माया परिकीर्तिता। नारायणार्धाङ्गभूता तेन तुल्या च तेजसा। सदा तस्य शरीरस्था तेन नारायणी स्मृता। निर्गुणस्य च नित्यस्य वाचकश्च सनातनः। सदा नित्या निर्गुणाया कीर्तिता सा सनातनी। जयः कल्याणवचनो ह्याकारो दातृवाचकः। जयं ददाति या नित्यं सा जया परिकीर्तिता। सर्वमङ्गलशब्दश्च सम्पूर्णैश्वर्यवाचकः। आकारो दातृवचनस्तदात्री सर्वमङ्गला। नामाष्टकमिदं सारं नामार्थः सह संयुतं। नारायणेन यद्रक्तं ब्रह्मणेनाभिपङ्कजे। तस्मै दत्त्वा निद्रितश्च बभूव जगतां पतिः। मधुकैटभो दुर्दान्तौ ब्रह्माणां हस्तुमुद्यतौ। स्तोत्रेणानेन स ब्रह्मा स्तुतिं नत्वा चकारः। साक्षात्स्तुता तदा दुर्गा ब्रह्मणे कवचं ददौ। इति श्री ब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे ब्रह्मकृत सर्वमङ्गलास्तोत्रम्। अथ श्री कामाख्यास्तोत्रम्। अथ श्री विष्णुविजयस्तोत्रम्। देवा ऊचुः नतास्म विष्णु जगदादिभूतं सुरासुरेन्द्रं जगता प्रपालकं। यन्नाभिपद्मा किल पद्मयोनिर्बभूव तं वै शरणं गताः स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे। नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रिविनाशनाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। म्लेच्छान्तकायापि च कल्किनात्रे नामः पुनः क्रोडवपुर्धराय जगद्धितार्थ च युगे युगे भवान् बिभर्ति रूपं त्वसुराभवाय निषीदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यक्षेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देहहितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालान् गृहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारणं न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वरिते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कतमोऽपि देव ज्ञातुर्महर्त्य विपकञ्च बुद्धिः ऋते भवत्पादपरायणं जनं तेनागतः स्मः शरणं शरण्यं। व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं वो युष्मस्तोत्रेण साम्प्रतं य इदं प्रपठेद्भक्त्या विजयस्तोत्रं मादरात् न तस्य दुर्लभं देवा त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यग्दस्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाश्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। अथ श्री विष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जल्कल्मसन्निभः आग्नेयामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः स बाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः एवं रक्षाविधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। अथ श्री अष्टलक्ष्मीस्तोत्रम्। सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममये मुनिगणवन्दितमोक्षप्रदायिनि मञ्जुले भाषिणि वेदनुते पङ्कजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम्। ऐकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजितशीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये रथगजतुर्गपदादिसमावृत्तिपरिजनमण्डितलोकनुते हरिहर ब्रह्मसुपूजितसेविततापनिवारणपादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी परिपालय माम्। ऐ खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधिलोकहितैषिणि स्वरसप्तभूषितगाननुते सकलसुरासुरदेवमुनीश्वरमानववन्दितपादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि सदा पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चितकुङ्कुमधूसरभूषितवासितवाद्यनुते कनकधरास्तुतिवैभववन्दितशङ्करदेशिकमान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम्। प्रणतसुरेश्वरि भारति भार्गवि लोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमावृतहास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मि सदा पालय माम्। धिमि धिमि धिं धिमि धिं धिमि धिं धिमि दुन्दुभिनादसुपूर्णमये घुम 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 शङ्खनिनादसुवाद्यनुते। वेदपुराणेतिहाससुपूजितवैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मी परिपालय मां, धनलक्ष्मी परिपालय मां। अथ श्री सर्वमङ्गलास्तोत्रम्। ब्रह्मोवाच। दुर्गे शिवे भये माये नारायणि सनातनी जये मे मङ्गलं देहि नमस्ते सर्वमङ्गले। दैत्यनाशार्थवचनो दकारः परिकीर्तितः उकारो विघ्ननाशार्थ वाचको वेदसम्मतः। रेफो रोगघ्नवचनो गश्च पापघ्नवाचकः भयशत्रुघ्नवचनाश्च आकारः परिकीर्तितः। स्मृत्युक्तिस्मरणाद्यस्या एते नश्यन्ति निश्चितम् अतो दुर्गा हरेः शक्तिर्हरिणा परिकीर्तिता। विपत्तिवाचको दुर्गा आकारो नाशवाचकः। दुर्गं नश्यति या नित्यं सा च दुर्गा प्रकीर्तिता। दुर्गे दैत्येन्द्रवचनो वाकारो नाशवाचकः। तं ननाश पुरा तेन बुधै दुर्गाः प्रकीर्तिता। सश्च कल्याणवचना इकारोत्कृष्टवाचकः समूहवाचकश्चैव वाकारो दातृवाचकः। श्रेयः सङ्घोत्कृष्टदात्री शिवा तेन प्रकीर्तिता। शिवराशिर्मूर्तिमते शिवा तेन प्रकीर्तिता। शिवो हि मोक्षवचना साकारो दातृवाचकः। स्वयं निर्वाणदात्रीया सा शिवा परिकीर्तिता। अभयो भयनाशोक्तस् आकारो दातृवाचकः। प्रददात्यभयं सद्यः सा भया परिकीर्तिता। राजश्रीवचनो माश्च याश्च प्रापणवाचकः। तां प्रापयति या नित्यं सा माया परिकीर्तिता। माश्च मोक्षार्थवचनो याश्च प्रापणवाचकः। तं प्रापयति या सद्यः सा माया परिकीर्तिता। नारायणार्धाङ्गभूता तेन तुल्या च तेजसा। सदा तस्य शरीरस्था तेन नारायणी स्मृता। निर्गुणस्य च नित्यस्य वाचकश्च सनातनः। सदा नित्या निर्गुणाया कीर्तिता सा सनातनी। जयः कल्याणवचनो ह्याकारो दातृवाचकः। जयं ददाति या नित्यं सा जया परिकीर्तिता। सर्वमङ्गलशब्दश्च सम्पूर्णैश्वर्यवाचकः। आकारो दातृवचनस्तदात्री सर्वमङ्गला। नामाष्टकमिदं सारं नामार्थः सह संयुतं। नारायणेन यद्रक्तं ब्रह्मणेनाभिपङ्कजे। तस्मै दत्त्वा निद्रितश्च बभूव जगतां पतिः। मधुकैटभो दुर्दान्तौ ब्रह्माणां हस्तुमुद्यतौ। स्तोत्रेणानेन स ब्रह्मा स्तुतिं नत्वा चकारः। साक्षात्स्तुता तदा दुर्गा। ब्रह्मणे कवचं ददौ। इति श्री ब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे ब्रह्मकृत सर्वमङ्गलास्तोत्रम्। अथ श्री कामाख्यास्तोत्रम्। अथ श्री विष्णुविजयस्तोत्रम्। देवा ऊचुः नतास्म विष्णु जगदादिभूतं सुरासुरेन्द्रं जगता प्रपालकं यन्नाभिपद्मा किल पद्मयोनिर्बभूव तं वै शरणं गताः स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रिविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो। नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनात्रे नामः पुनः क्रोडवपुर्धराय जगद्धितार्थ च युगे युगे भवान् बिभर्ति रूपं त्वसुराभवाय निषीदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यक्षेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देहहितार्थमेव निपातितो देवधर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालान् गृहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारणं न ते परं जीवमजीवमीश। यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वरिते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कतमोऽपि देव ज्ञातुर्महर्त्य विपकञ्च बुद्धिः ऋते भवत्पादपरायणं जनं तेनागतः स्मः शरणं शरण्यं। व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं वो युष्मस्तोत्रेण साम्प्रतं य इदं प्रपठेद्भक्त्या विजयस्तोत्रं मादरात् न तस्य दुर्लभं देवा त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यग्दस्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाश्रवणान्नरः। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। अथ श्री विष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात्। पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः। ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलधृग्विष्णुः पद्मकिञ्जल्कल्मसन्निभः। आग्नेयामरविन्दाक्षो मुसली मधुसूदनः। त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः। वायव्यां माधवो वज्रे तरुणादित्यसन्निभः। ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः। विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः। अधश्च पद्मनाभो मे सहस्रांशु समप्रभः। सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः। इन्द्रगोपप्रभः पायात् पाशहस्तो पराजितः। स बाह्याभ्यन्तरे देहमव्याद्यामोदरो हरिः। एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः। एवं रक्षाविधायाथ दुर्धर्षो जायते नरः। सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। अथ श्री अष्टलक्ष्मीस्तोत्रम्। सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममये। मुनिगणवन्दितमोक्षप्रदायिनि मञ्जुले भाषिणि वेदनुते। पङ्कजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुते। जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम्। ऐकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये। क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते। मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते। जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये। सुरगणपूजितशीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते। भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते। जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये। रथगजतुर्गपदादिसमावृत्तिपरिजनमण्डितलोकनुते। हरिहर ब्रह्मसुपूजितसेविततापनिवारणपादयुते। जय जय हे मधुसूदन कामिनि गजलक्ष्मी परिपालय माम्। ऐ खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये। गुणगणवारिधिलोकहितैषिणि स्वरसप्तभूषितगाननुते। सकलसुरासुरदेवमुनीश्वरमानववन्दितपादयुते। जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि सदा पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये। अनुदिनमर्चितकुङ्कुमधूसरभूषितवासितवाद्यनुते। कनकधरास्तुतिवैभववन्दितशङ्करदेशिकमान्यपदे। जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम्। प्रणतसुरेश्वरि भारति भार्गवि लोकविनाशिनि रत्नमये। मणिमयभूषितकर्णविभूषण शान्तिसमावृतहास्यमुखे। नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते। जय जय हे मधुसूदन कामिनि विद्यालक्ष्मि सदा पालय माम्। धिमि धिमि धिं धिमि धिं धिमि धिं धिमि दुन्दुभिनादसुपूर्णमये। घुम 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 शङ्खनिनादसुवाद्यनुते। वेदपुराणेतिहाससुपूजितवैदिकमार्गप्रदर्शयुते। जय जय हे मधुसूदन कामिनि धनलक्ष्मी परिपालय मां। धनलक्ष्मी परिपालय मां। अथ श्री सर्वमङ्गलास्तोत्रम्। ब्रह्मोवाच। दुर्गे शिवे भये माये नारायणि सनातनी। जये मे मङ्गलं देहि नमस्ते सर्वमङ्गले। दैत्यनाशार्थवचनो दकारः परिकीर्तितः। उकारो विघ्ननाशार्थ वाचको वेदसम्मतः। रेफो रोगघ्नवचनो गश्च पापघ्नवाचकः। भयशत्रुघ्नवचनाश्च आकारः परिकीर्तितः। स्मृत्युक्तिस्मरणाद्यस्या एते नश्यन्ति निश्चितम्। अतो दुर्गा हरेः शक्तिर्हरिणा परिकीर्तिता। विपत्तिवाचको दुर्गा आकारो नाशवाचकः। दुर्गं नश्यति या नित्यं सा च दुर्गा प्रकीर्तिता। दुर्गे दैत्येन्द्रवचनो वाकारो नाशवाचकः। तं ननाश पुरा तेन बुधै दुर्गाः प्रकीर्तिता। सश्च कल्याणवचन इकारोत्कृष्टवाचकः। समूहवाचकश्चैव वाकारो दातृवाचकः। श्रेयः सङ्घोत्कृष्टदात्री शिवा तेन प्रकीर्तिता। शिवराशिर्मूर्तिमते शिवा तेन प्रकीर्तिता। शिवो हि मोक्षवचना साकारो दातृवाचकः। स्वयं निर्वाणदात्रीया सा शिवा परिकीर्तिता। अभयो भयनाशोक्तस् आकारो दातृवाचकः। प्रददात्यभयं सद्यः सा भया परिकीर्तिता। राजश्रीवचनो माश्च याश्च प्रापणवाचकः। तां प्रापयति या नित्यं सा माया परिकीर्तिता। माश्च मोक्षार्थवचनो याश्च प्रापणवाचकः। तं प्रापयति या सद्यः सा माया परिकीर्तिता। नारायणार्धाङ्गभूता तेन तुल्या च तेजसा। सदा तस्य शरीरस्था तेन नारायणी स्मृता। निर्गुणस्य च नित्यस्य वाचकश्च सनातनः। सदा नित्या निर्गुणाया कीर्तिता सा सनातनी। जयः कल्याणवचनो ह्याकारो दातृवाचकः। जयं ददाति या नित्यं सा जया परिकीर्तिता। सर्वमङ्गलशब्दश्च सम्पूर्णैश्वर्यवाचकः। आकारो दातृवचनस्तदात्री सर्वमङ्गला। नामाष्टकमिदं सारं नामार्थः सह संयुतं। नारायणेन यद्रक्तं ब्रह्मणेनाभिपङ्कजे। तस्मै दत्त्वा निद्रितश्च बभूव जगतां पतिः। मधुकैटभो दुर्दान्तौ ब्रह्माणां हस्तुमुद्यतौ। स्तोत्रेणानेन स ब्रह्मा स्तुतिं नत्वा चकारः। साक्षात्स्तुता तदा दुर्गा ब्रह्मणे कवचं ददौ। इति श्री ब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे ब्रह्मकृत सर्वमङ्गलास्तोत्रम्। अथ श्री कामाख्यास्तोत्रम्।